गजेन्द्रमोक्ष श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि परमं जाप्यं प्राक्जन्मन्यनुशिक्षितं गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपथ्ये स्वयम्भुवं यः स्वात्स्निदं निजमाययार्पितम् क्वचित् विभातं क्व तत्तिरोहितम् तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्विमितेषु कृष्णषु लोकेषु कालेषु च सर्वहेतुषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारेऽभि विभुः न यस्य देवारिषयः पदं विदुर्जन्तुः पुनः कोरतिगन्तुमीरितुं यथा नटस्यास्यभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकप्रतमप्रणं वने भूतात्मभूता सुहृदः समेगतिः न विद्यते यस्य जन्म न जन्मकर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाव्ययसम्भवाय यः तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेनन्तशक्तये अरूपायोररूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मयेण विपस्चिता, नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमु ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये मुला नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताच्छाययोक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नचिदूष्मपाय तक्षोभविस्फूर्जितमानसाय नैष्कर्मभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि, मातृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय न मूलयाय स्वांशेन सर्वतनुभिन्नमनसि प्रतीत प्रत्यकृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु सक्ते दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु तप्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं एवै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्मपरम्परेशम् अव्यक्तमाध्यात्मिकयोगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर अनन्तमाध्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फलक्याच कलयाकृताः यथार्चितशोह्नेः सवितुर्गभस्तयो निर्यान्तिसन्न्यान्तिसकृत्स्वरोचिषः तथा यतोऽयम् गुणसम्प्रवाहो बुद्धिर्मनः खानिशरीरसर्गाः सवेन देवासुरमद्यतिर्यम् न स्त्री न षण्डो न पुमान्नजन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताशदेशः जिजीविषेणाहमिहामुया किम् अन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन यस्य विप्लवस्तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वम् अविश्वं विश्ववेदसं भिश्व विश्वाश्मानमजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्दितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयाखिलधीगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणां मनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्छक्त्या हन्धियाहतं तं दुरत्ययामाहात्मयम् भगवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमाना नैते तत्राखिलामरमयो हरिराविरासी तं तद्वदार्तमुपलभ्य जगन्निवासः स्तोत्रम् निशम्य दि छन्दोमयेन करुणेन समुच्यमानश्चक्रायुधोऽभ्य कमदाशूयतो गजेन्द्रः सोवन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गुरुत्मति हरिम्ख उपातचक्रम् उत्क्षिप्य साम्बुजकरम् गिरमाह कृच्छ्रा नारायणाखिलगुरो भगवन्नमस्ते तम्बीक्ष पीडितमजः सहसा भतीर्य सग्राहमाशु सरसः कृपयो जहार ग्राहादविपाटितमुखादरिणा गजेन्द्रम् सम्पश्यतां हरिरमो मुचदुस्त्रियाणाम्